तदेशाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतितिष्ठति एतमग्निं चिनुते य उच्चैनमेवं वेद जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागं सर्वत्वाय पुष्करपर्णगं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगं रुक्मः अमृतं पुरुषः एतावद्वा वा अस्ति यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्धिया इति वायवश्वा रश्मिपतयः लोकं पृणश्छिद्रं पृण यास्तिस्रः परमजाः इन्द्रघोषा वो वसुभिरेवाह्येवेति पञ्चचितय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं पृणयाद्वितीयामुपदधाति पञ्चपदा वै विराट तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य ऊचैनमेवं वेद अग्निं प्रणीयोपसमाधाय तमभितैता अभिष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति अथ हस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नानावा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नाचिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपानुवाक्यमाशुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वानः इति वृषा वा अग्निः वृषाणो सग्गस्फालयेत हन्येतास्य यज्ञः तस्मान्नानुषज्जः सोत्तरवेदिषु क्रतुषु चिन्वीत उत्तरवेद्यागैरग्निश्चीयते प्रजाकामश्चिन्वीत
प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वेद सज्ञानं वा एतत् पशूनाम् यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वेद आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयावी चिन्वेद आपो वै भेषजमेवास्मै करोति सर्वमायुरेति अभिचरद्गश्चिन्वेद वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति स्तृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वेद एतावद्वा वा आस्ति यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वर्षति न धावेत अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सु मूत्रपुरीशं कुर्यात् न निष्ठीवेत न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यन्वाधितिष्ठेत एतस्याग्नेरनभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातु कान्येन मोदकानि भवन्ति अघातुका आपः येतमग्निं चिनुते य ऊचैनमेवं वेद इमानुकं भुवनासीषधेम इन्द्रश्च विश्वे च देवाः यज्ञं च नस्तन्वं च प्रजां च आदित्यैरिन्द्रः सहसीषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवज मामुहुः सुखादिन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायम्भुवाः ये शरीराण्यः कल्पयन् ते देहं कल्पयन्तु मा च ते ख्यास्मतीरिषत उत्तिष्ठत मा स्वप्त अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवा सुवासा आह अष्टाचक्रानवद्वारा देवानां पुरयोध्या तस्यागं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः विभ्राजमानागं हरिणीं यशसा सम्परिवृतां पुरगं हिरण्मयीं ब्रह्मा विवेशा पराजिता
पराङ्त्येत्यजामयी पराङ्त्येत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्त्रयते यद्योषिद्यत्पतिव्रता अरिष्टं यत्किञ्च क्रियते अग्निस्तदनु वेधति अश्रुतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् वृष्णिभिः अपेतवीतविच सर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तोभिर्व्यक्तम् यमो ददात्ववसानमस्मै न मृणन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु च ये हिताः रेतः पीता अण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्म बिलवम् पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु स ह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहाहित विशीर्णीं रुद्रशीर्ष्णीं च अपेतो निरहृतिगंहतः परिबाधगश्वेतकुक्षं निजङ्गं शबलोदरं सतान् वाचायया सह अग्नेनाशयसन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्यां च दीधिरे रथेन किगंशुकावता अग्नेनाशयसन्दृशः पर्जन्याय प्रगायत दिवस्पुत्राय मीढुषे स नो यवसमिच्छतु इदं च वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरन्तद्युयोत मयो भूर्वातो विश्वकृष्टयस्संस्त्वस्मै सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीना गवां कृणोत्यवर्तां पर्जन्यः पुरुषीणां पुनर्मामैत्विन्द्रियम् पुनरायुः पुनर्भगः पुनर्ब्राह्मणमैतुमा पुनर्द्रविणमैतुमा यन्मेद्यरेतः पृथिवीमस्कान यदोषधीरः प्यसरद्यदापः
इदं तत् पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेतः प्रसिच्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अभ्यस्तिरोधाजायत तव वैश्रवणः सदा तिरोधेहि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रीं मायां वैश्रवणः पृथग्गं सहस्रबन्धुरं पुरुश्चक्रगं सहस्राश्वम् आस्थायायाहीनो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो अस्ति हिरण्यमश्वान असाम सुमतौ यज्ञस्य श्रियं बिभ्रतोऽन्नमुखीं विराजम् सुदर्शने च क्रौञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्ता सगंहार्यन्नगरं तव इति मन्त्रा आह कल्पोत ऊर्ध्वं यदि बलिगं हरेत हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूतधिपतये नम इति अथ बलिगं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वैश्रवणः ब्राह्मणा वयग्गस्मः नमस्ते अस्तु मामाहिगंसीः अस्मात् प्रविशन्नमधीति अथ तमग्निमादधीत यस्मिन्नेतत् कर्म प्रयुञ्जीत तिरोधाभूः तिरोधाभुवः तिरोधास्वः तिरोधाभूर्भुवस्सुवः सर्वेषां लोकानामाधिपत्ये सीदेति अथ तमग्निन्मिन्धीत यस्मिन्नेतत् कर्म प्रयुञ्जीत तिरोधाभूः स्वाहा तिरोधाभुवः स्वाहा तिरोधास्वः स्वाहा तिरोधाभूर्भुवः स्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्हुता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्ः काले प्रयुञ्जीत परः सुप्तजनाद्वेपि मास्म प्रमाद्यन्तमाध्यापयेत् सर्वार्था सिद्ध्यन्ते य एवं वेद क्षुध्यन्निदमजानताम् सर्वार्था न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये श्रितः तस्मा इममग्रपिण्डं जुहोमि समेऽर्थान्मा विवधीत मयि स्वाहा राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः
प्रतिष्ठागं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृडीका सरस्वती माते व्योम सन्दृशी संवत्सरमेतद्व्रतं चरेत द्वौ वा मासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिश्रवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा भैक्षमश्नीयात् औदुम्बरीभिः समिद्भिरग्निं परिचरेत पुनर्मामैत्विन्द्रियमित्येतेनानुवाक्येन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाकाण्डऋषयः अरण्येऽधीयेरन्न भद्रं कर्णेभिरिति द्वे जपित्वा महानाम्नीभिरुदकगं सग्गस्पर्श तमाचार्यो दद्यात् शिवानश्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा कंसं वासश्च क्षौमम् अन्यद्वा शुक्लं यथा शक्ति वा एवगस्वाध्यायधर्मेण अरण्येऽधीयेत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः।